नमस्ते महोदय। नमस्ते महोदय। नमस्ते। महोदय प्रणामः। हाँ, हेलो। जी गुरु जी प्रणाम। प्रणाम प्रणाम। हाँ, गुरु जी राजेश है। स्वागत। हाँ, बोलिए। जी आ, यदि वयं जानीमः एव अस्यां कार्यशालायां मुख्यवक्तृत्वेन अस्माकं गुरुचरणाः एव विद्यन्ते। हाँ। हाँ? देवाराधनम् आद्य तोष्ण्याम्। नीचे बटनों को मत टच करिए। देवाराधनम् गुरु जी प्रणाम। हाँ, भैया नमस्कार। मध्ये पूज्यानां गुरुचरणानाम् अनेक शास्त्रेषु कृतभूरिपरिश्रमाणां शास्त्रार्थ महारथीनां अस्माकं बहु भूरिश्रमेण पाठितानां बहुत पंडित रामकृष्ण गुरुचरणानां श्री सीताराम वैदिक आदर्श संस्कृत महाविद्यालय एवं च कार्यशालायां भागीपक्षतः स्वागतं विहरामः। एवं च अद्य अंतिम दिवसस्य कार्यक्रमे पुनः व्याख्यानाय सर्वपक्ष निवेद्यन्ते अस्माभिः गुरुचरणान्। येने ऋतः प्रवर्तन्ते प्राणिनः शेषु कर्मसु तं वन्दे परमात्मानं स्वात्मानं सर्वदेहिनां। नमो नवघनश्याम कामकामितदेहिने कमलाकामसौदाम कणकान्तिगृहिणे। ग्रंथ ग्रंथि विदारणे निपुणः प्रज्ञावतां पारधि यस्याध्यापन गौरवेन बटवः शास्त्रार्थ पारंगता संकल्पेन तनोति लोक विभवं शास्त्रा लोकानुसारं सदा तम श्री पारसनाथ लोक विदितं वंदे वेदात समुपस्थिताः अध्येतारः अद्य सुप्रकाश साधक अनुमान विषये चर्चा क्रियते। तत्र इतः पूर्वम् अनुभूतिः स्वयं सुप्रकाशानुभूतित्वात् इत्यत्र अनुभूतित्व हेतौ संभाविताः दोषाः
ग्रंथकारेण निराकृताः। अथ च यदि संदिग्ध व्यभिचारस्य आशंकया संदेहेन वा व्यभिचारः आशंकते तच व्यभिचारोऽपि निराकृतः एतश्च अनुकूलतर्कः अत्र वर्तते। अनुभूतेः वेद्यत्वे जगदान्ध प्रसंगादि बाधक तर्काः वर्तन्ते, परंच प्रतिवादे पुनः आक्षिपति। घट ज्ञानवान अहमस्मि अनव्यवसाय ज्ञानम। अनव्यवसाय ज्ञानञ्च व्यवसाय ज्ञान विषयकं ज्ञानं भवति। अनव्यवसाय ज्ञाने व्यवसाय ज्ञानं विषयो भवति। अतः अनव्यवसाय ज्ञानस्य व्यवसाय ज्ञानं विषयः वेद्यः। अतः वेद्यत्वं ज्ञाने अनव्यवसाय ज्ञान वेद्ये ज्ञाने वेद्यत्वं स्वप्रकाशत्वाभावः अस्ति इति। अतः तत्र स्वप्रकाशत्वाभावः अस्ति। तच्च अनुव्यवसाय ज्ञानं प्रत्यक्ष सिद्धं तेन ज्ञानेन अनुव्यवसाय ज्ञानेन व्यवसाय ज्ञाने वेद्यता प्रत्यक्ष सिद्ध। अतः प्रत्यक्ष सिद्ध साध्याभावः भावेन अयम अनुभूतित्व हेतु बाधितो भविष्यति। यत्र पक्षे प्रमाणांतरेण साध्याभावः निश्चितः भवेत् तस्मिन् पक्षे यः हेतुः स्वसाध्यं साधयितुं प्रवर्तते स हेतुः बाधितो भवति। प्रमाणांतरेण पक्षे साध्याभाव निश्चयः बाधः तदयुक्तः हेतुः बाधितः। यथा कश्चित् प्रयोगः क्रियते ह्रदः बन्धिमान् धूमात्। अत्र साक्षातेव धूमाभावः वर्तते स्वरूपा सिद्धिः हृदये नास्ति। यदि च कश्चित् तत्रैव ह्रदः बन्धिमान् जलात् तत् जलम हेतु तो तत्र वर्तते परंतु जल हेतुना हृदय बंधि साध्यम साधयितुं न शक्यते। यतश्च तत्र बन्ध्याभावः हृदय प्रत्यक्ष सिद्धः। अतः प्रत्यक्ष सिद्ध साध्याभावेन प्रत्यक्ष सिद्धेन साध्याभावेन हेतुः बाधितो भवति। तद्वदेव अत्र अनुभूतौ स्वप्रकाशत्वं यदि साधयति कश्चित्
तत्र घटज्ञानवानहमस्मि इति अनुव्यवसाय ज्ञान वेद्यता प्रत्यक्ष सिद्धा अस्ति। अतः ये प्रत्यक्ष सिद्ध वादेन अनुमिते उदयो न भवति। बाधा साक्षात् अनुमिते प्रतिबंधको भवति। व्याप्ति तो भवितुमर्हति। यथा बह्नि अनुष्णः द्रव्यत्वात् जलवत् एतादृशम् अनुमानं कश्चित् प्रीयते। तत्र जले द्रव्यत्वमपि अस्ति अनुष्णत्वमपि अस्ति। पृथिव्याम् अनुष्णत्वमपि अस्ति द्रव्यत्वमपि अस्ति। एवं वायु अनुष्णत्वमस्ति द्रव्यत्वमस्ति। अतः अनुष्णत्वरूप साध्यस्य व्याप्ति द्रव्यत्व हेतु गृह्यते। तच्च द्रव्यत्वं पर्वतेऽपि अस्ति। तत्तज द्रव्यत्वं बन्धौ अपि अस्ति। अतः द्रव्यत्व हेतुना यदि केनचित् प्रतिभागिना तत्र अनुष्णत्वं साधयितुं प्रवर्तते तदा प्रत्यक्ष सिद्धेन उष्णत्वेन अनुष्णत्व बन्धि अनुष्णत्ववान् द्रव्य बन्धि अनुष्णत्ववान् इति अनुमितेः बाधो भवति। द्वितीयं ज्ञातो घटः इति। ज्ञान विषयीभूतो घटः। ज्ञान विषयीभूतो घटः इत्यत्रापि ज्ञातः घटः मया इत्यादि येन केनापि येन ज्ञातः घटः अस्ति इति ज्ञान विषयीभूतः यदि घटः संजाता तो ज्ञान विषयत्वं घटे। अतः घट ज्ञान विषयता घटे तद विषयी घटः स च घटः मया इदानीं ज्ञायते। ज्ञातो घटः मया। एतस्मिन् काले ज्ञातो घटः मया। अतः ज्ञान विषयीभूतस्य घटस्य विषयं कुर्वत् ज्ञानं विशेषणीभूतस्य ज्ञानस्यापि विषयं करिष्यते। अतः अत्रापि ज्ञानस्य ज्ञान विषयता प्रत्यक्ष सिद्धा इति। अतः ज्ञान विषयत्वं साध्याभावः तच्च अनुभूतो प्रत्यक्ष सिद्धः। अतः बाधः घट ज्ञानवानस्मि ज्ञातो घटः इति प्रत्यक्षेण घट ज्ञानवानहमस्मि एतद् ज्ञानं प्रत्यक्षम् अनुव्यवसायात्मक ज्ञानं प्रत्यक्षं तद प्रत्यक्षात्मक ज्ञानस्य विषयः साक्षात् अनुव्यवसाय ज्ञानं ज्ञातो घटः इति यत् प्रत्यक्षात्मकं ज्ञानं तस्य विषयः ज्ञान विषयीभूतः घटः प्रत्यक्षात्मक ज्ञानस्य तस्य विशेषणीभूतं ज्ञानमस्ति।
अतः तदपि यतस्य ज्ञान विषयीभूतः घटः ज्ञान विषयः यदि तदा विशेषण कोटो प्रविष्टस्य ज्ञानस्यापि ज्ञान विषयता संपन्ना अनुभूते वेद्यत्व प्रसिद्धे कालातयापदिष्टता कालात्यवेदिष्टता नाम बाधा बाधः इति चेत अत उच्यते नः वेद्यत्व व्यतिरेकेण तस्याः स्वतः स्फुरणेनापि साधक व्यवहारोपपत्तेः अत्र उच्यते घट ज्ञानवान अहमस्मि इति तु यद अनुव्यवसाय ज्ञानम तद अनुव्यवसाय ज्ञानम तो निराकृतं पूर्वं परंतु अनुव्यवसाय ज्ञानम न संभवति इति पूर्वम् उक्तम् यतः येन आत्मनः संयोगेन व्यवसायात्मकं ज्ञानं जायते तेनैव आत्मनः संयोगेन अन्येन वा इति उभयत्रापि दोषः प्रदत्तः तथापि अनुभवो तो भवति घट ज्ञानवान् अहमस्मि तदुच्यते वेदत्व व्यतिरेकेण वेदत्वाभावेन न अस्माकं नये तस्याः अनुभूतेः स्वतः स्फुरणेन स्वतः स्फुरणं नाम प्रकाशः वेदत्व व्यतिरिक्त वेदत्वाभावेन तस्याः अनुभूतेः स्वतः प्रकाशेन स्फुरणेन तादृक व्यवहारः घट ज्ञानवान् अहमस्मि ज्ञातो घटः इति वा व्यवहारः संपद्यते अतः तत्र अनुभूतेः वेद्यत्वं यदि स्यात् तदैव तादृशः व्यवहारः स्यात् अयं नियमः नास्ति सच व्यवहारः संपद्येत मास्तु अनुभूतेः वेद्यत्वं वेद्यत्वाभावोऽपि तादृशस्य व्यवहारस्य संभवे अनुभूते वेद्यत्वं नाङ्गीक्रियते यदि घट ज्ञानवान् अहमस्मि ज्ञातो घटः इत्यादि व्यवहाराः अनुभूतेः वेद्यत्वमन्तरा न सम्पद्येयन् तदा अनुभूतेः वेद्यत्वं स्वीकर्तव्यं परञ्च यदि च एते व्यवहाराः अनुभूतित्व वेद्यत्वमन्तरेण सम्भवन्ति स्वतः स्फुरणेनापि सम्भवन्ति तदा अनुभूतेः वेद्यत्वस्य स्वीकृतिः न उचिता अतएव अथ च किंच अपरोपि दोषः भवद्भिः प्रतिपादितं ज्ञातो घटः वा विदितो घटः वा एकमेव सदृशमेव किंच विदितो घटः इत्यत्र अनुव्यवसायेन विदितो घटः विदितं घटं पश्यामि इति विदितो घटः एतादृशं यदि अनुव्यवसायात्मकं ज्ञानम् अस्ति तस्य अनुव्यवसायात्मक ज्ञानस्य यदि भवता यो हि भवतः अनुभूतेः वेद्यत्वं स्वीक्रियते तन्न समीचीनम् विदितो घटः
इत्यत्र अनुव्यवसाय ज्ञानेन घटस्यैव विदितत्वम्। विदितत्वम् विदितो घटः इत्यत्र विदितत्वम् वेद्यत्वम् घटस्यैव अस्ति न तो वित्तेः। वित्तिः ज्ञानम वित्तेः ज्ञानस्य ज्ञानस्य विदितत्वं नास्ति। कथम अत्र भवद्भिः ज्ञानस्य विदितत्वं स्वीक्रियते। यतस्य विदितो घटः इति अनुव्यवसायेन घटस्य विदितत्वं विदितत्वं स्वीक्रियते। तदा वित्ते विदितत्वं कथं स्वीक्रियते। यदि वित्तेः विदितत्वं नास्ति, विदितत्वं नाम विदितः ज्ञान विषयः तत्प्रकारीभूतं विदितत्वं मान ज्ञान विषयत्वम्। घट विशेषणत्वात् विदितत्वम् इत्यत्र घटस्य विशेषणम्। यस्य विदितत्वं विशेषणं स एव ज्ञान विषयताम् अर्हते। विदितो घटः इत्यत्र यदि इत्यत्र अनुव्यवसायेन घटस्य विदितत्वं यदि स्वीक्रियते तो विदितत्वं घटस्य विशेषणम्। अतः घट एव विदित घट एव ज्ञान विषयः। अपि च अनुभूतेः प्रत्यक्षतायामपि तद प्रत्यक्षेनैव अनुभाव्यत्वस्य अप्रत्यक्षीकरणात् न प्रत्यक्ष विरुद्धता अत्र अन्यत् प्रतिपाद्यते। अनुभूते अत्र अनुभूते प्रत्यक्षता तो वर्तते न अस्ति। यदि च विदितत्वं घटे विशेषं विदितो घटः ज्ञान विषयीभूतं घटं पश्यामीति। अतः न केवल घटस्य प्रत्यक्षता अपितु घट विशेषणे भूतस्य ज्ञानस्यापि प्रत्यक्षता वर्तते। अतः प्रत्यक्ष विषयता यथा विशेष भूतस्य ज्ञान घटस्य तद्वदेव विशेषणे भूतस्य ज्ञानस्यापि अस्ति। ज्ञान विषयः घटः प्रत्यक्षीक्रियते। अतः घटः यदि प्रत्यक्षीभूतः तदा न केवलः घटः प्रत्यक्षीभूतः अपितु ज्ञान विषयीभूतः घटः प्रत्यक्षीभूतः। अतः विशेषण विधया अनुभूतेरपि प्रत्यक्षता तत्रुच्यते भवतु नाम अनुभूतेः प्रत्यक्षता। परंतु तत्प्रत्यक्षेण येन प्रत्यक्षेण प्रतीक्षीक्रियते अनुभूतिः तत्प्रत्यक्षेण अनुभूतेः वेद्यता न प्रतीक्षीक्रियते। वेद्यत्वमेव अनुभूतेः वेद्यत्वमेव साध्याभावः। तस्य साध्याभावस्य प्रमाणान्तरेण तत्र प्रमितत्वं भाव्यं साध्याभावः प्रमाणान्तरेण सह साध्याभावः ज्ञातो स्यात्। अत्र साध्याभावः वेद्यत्वं तस्य प्रत्यक्षता भवद्भिः स्वीक्रियते। केन ज्ञानेन विदितो घटः ज्ञान विषयीभूतः घटः एतद् प्रत्यक्ष ज्ञानेन घटस्य प्रत्यक्षता तद् विशेषीभूत वित्तेः ज्ञानस्य प्रत्यक्षता।
अतः ज्ञानस्य प्रत्यक्षता जाता नेन प्रत्यक्षेण न तु ज्ञानगत वेद्यत्वस्य। ज्ञानगत वेद्यत्वं साध्याभावः तस्य यदि प्रत्यक्षता स्यात् एतद् ज्ञानेन तदैव साध्याभाव प्रत्यक्षता तदेव उच्यते अनुभूते प्रत्यक्षतायां तत् प्रत्यक्षेण अनुभूति विषयक प्रत्यक्षेण अनुभाव्य तद अनुभाव्यत्वस्य अनुभूते वेद्यत्वस्य अप्रत्यक्षीकरणात् येन प्रत्यक्षेण अनुभूति प्रत्यक्षीक्रियते तेन प्रत्यक्षेण अनुभूतिगत वेद्यत्वं वेद्यत्वस्य प्रत्यक्षत्वं नास्ति। वेद्यत्वं न प्रत्यक्षीक्रियते। अतः न प्रत्यक्ष विरुद्धता प्रत्यक्ष ज्ञानेन विरोधः साध्याभाव सिद्धि इति विरोधः तदैव स्यात् यदि प्रत्यक्ष ज्ञानेन साध्याभाव सिद्धा स्यात् तदैव एतदनुमाने अनुमानस्य प्रत्यक्ष विरुद्धता स्यात्। यदि च प्रत्यक्षेण अनुभूतिरेव एतद् प्रत्यक्षेण अनुभूतिरेव प्रत्यक्षीकृता नानुभूति वेद्यता तदा अनुभूति वेद्यत्वाभावात् प्रत्यक्ष विरुद्धता नास्ति। किंतु अनुभूति प्रत्यक्ष सिद्धौ सते तत्र अनुभूति प्रत्यक्ष वेद्यतायाति। नहीं, बाधस्य अपरा व्यवस्था। बाधस्य इयं व्यवस्था अस्ति यत्र प्रमाणान्तरेण साध्याभावः गृह्यते। अत्र साध्याभावः अनुभूतिर्नास्ति। प्रत्यक्षेण अनुभूति गृह्यते सच अनुभूति पक्षीभूता न तो साध्याभाव रूपा। तेन प्रत्यक्षेण अनुभूति येन प्रत्यक्षेण अनुभूते विषयता तस्तेन प्रत्यक्षेण तदगत साध्याभाव रूपस्य वेद्यत्वस्य विषयता नास्ति। तदा तु बाधा न संभवति। परंच अनुभूते यदि प्रत्यक्षत्वं स्यात् तदा वेद्यत्वं तु समागतमेव भवतु न। समागतत्वं तदैव स्वीक्रियते अनुभूते वेद्यत्वम् अद्यावधि अनिश्चितम् अस्ति। अनुभूते वेद्यत्वं भवद्भिः साध्यते अस्माभिश्च तत्र स्वप्रकाशत्वं साध्यते। अतः अनुभूते प्रत्यक्ष विषयत्वेपि वेद्यत्वं न सिद्धमिति यतस्य अस्माभिः तद् स्वप्रकाशत्वं साध्यते भवद्भिः वेद्यत्वं साध्यते। अतः अनुभूतिरूपस्य प्रत्यक्षतां स्वीकृत्यैव अनुमान प्रयोगः अस्माभिः क्रियते। अनुभूति स्वयं स्वप्रकाशः यतस्य प्रत्यक्षीभूते प्रत्यक्षे एव साध्य साधनाय अनुमान प्रयोगः क्रियते। अतः अनुभूति तु प्रत्यक्षा अस्त्येव। तत्र प्रत्यक्षेऽपि अनुभूते वेद्यत्वं नास्ति। अस्माकं पक्षः वेद्यत्वमस्ति भवतां पक्षः। तस्य अनुभूतेः पक्षीभूतायाः अनुभूतेः एव वेद्यत्वम् यदि प्रतिपाद्यते प्रत्यक्षत्वम् यदि प्रतिपाद्यते तदा वेद्यत्वस्य
प्रत्यक्षत्वं न प्रतिपादितम्। यतस्य वेद्यत्वस्य प्रत्यक्षता अद्यावधि निश्चिता नास्ति। यदि वेद्यत्वस्य प्रत्यक्षता निश्चिता एव स्यात् तदा अनुभूतिः वेद्या वस्तुत्वात् इति अनुमान प्रयोगस्य आवश्यकता भवतां कृतेपि न स्यात्। अतएव येन प्रत्यक्षेण अनुभूतेः वेद्यत्वं येन प्रत्यक्षेण अनुभूते प्रत्यक्षतायामपि तद प्रत्यक्षेण तद अनुभूतिगत अनुभाव्यस्य अप्रत्यक्षीकरणात् प्रत्यक्ष विरुद्धता नास्ति। अयं दोषः एतद्दोष प्रदानेपि उच्यते। विशेषणीभूतस्य वेद्यता यथा भवद्भिः प्रतिपाद्यते। ज्ञातो घटः इत्यत्र ज्ञातो घटः इति प्रत्यक्षे विशेषणीभूते ज्ञानेपि वेद्यता यथा प्रतिपाद्यते तथा अनुव्यवसाय ज्ञाने अनुव्यवसाय ज्ञान वेद्यता भविष्यति। अतः येन ज्ञानेन अनुभूतेः वेद्यता अनुभूतेः प्रत्यक्षता तद ज्ञानेन अनुभूतेः वेद्यता न संभवति। येन ज्ञानेन अनुभूतेः प्रत्यक्षता अनुव्यवसाय ज्ञानेन अनुभूतेः व्यवसायात्मक ज्ञान से प्रत्यक्षता तद ज्ञानेन प्रत्यक्ष व्यवसाय ज्ञाने वेद्यत्वस्य व्यवसाय ज्ञान निष्ठ वेद्यत्वस्य प्रत्यक्षत्वं न संभवति। अनुव्यवसाय ज्ञानेन व्यवसाय ज्ञानस्य प्रत्यक्षता तु अस्ति परंतु अनुव्यवसाय ज्ञानेन व्यवसाय ज्ञानगत वेद्यत्वस्य प्रत्यक्षता न संभवति। यदि अनुव्यवसाय ज्ञानेन यथा व्यवसाय ज्ञानस्य प्रत्यक्षता तद्वदेव व्यवसाय ज्ञानगत वेद्यत्वस्यापि यदि प्रत्यक्षता स्वीक्रियेत सर्वैरपि मन्येत तदा व्यवसाय ज्ञानगत वेद्यत्वस्य अर्थात् वेद्यत्वस्य नाम स्वप्रकाशाभावस्य प्रत्यक्षता परिकल्प्यते तत्तु न संभवति। अन्यथा यदि अनुभूति प्रत्यक्षतायां तद प्रत्यक्षेण अनुभाव्यस्य प्रत्यक्षता स्वीक्रियेत तदा अनुव्यवसायेन अथ अन्यथा अनुव्यवसायेन व्यवसायस्य विशेषित वेद्यत्व ग्रहणे यदि येन ज्ञानेन ज्ञानस्य प्रत्यक्षत्वं तेनैव ज्ञानेन ज्ञानगत वेद्यत्वस्यापि प्रत्यक्षत्वं तदा अनुव्यवसाय ज्ञानेन व्यवसाय ज्ञानस्य प्रत्यक्षता अस्ति तदगत वेद्यत्वस्यापि प्रत्यक्षता स्यात् तदा व्यवसायस्य स्वविशेषित वेद्यत्व ग्रहणे अनुव्यवसाय ज्ञानेन व्यवसायस्य यदि अनुव्यवसाय ज्ञानेन व्यवसाय गण वेद्यत्वमपि गृह्यते तदा अनुव्यवसाय ज्ञाने यद वेद्यत्वम् अस्ति तच्च वेद्यत्वं ज्ञान विषयत्वं तद ज्ञान विषयत्वं
अनुव्यवसाय ज्ञान विषयत्वमेव वेद्यत्वमस्ति। यदि व्यवसाय ज्ञाने वेद्यत्वं गृह्येत अनुव्यवसाय ज्ञानेन तच्च वेद्यत्वम् अनुव्यवसाय ज्ञान विषयत्वम्। अतः अनुव्यवसाय ज्ञानेन अनुव्यवसाय ज्ञान वेद्यत्वं गृह्येत। यदि येन ज्ञानेन ज्ञानस्य प्रत्यक्षत्वं तेन ज्ञानेन एव ज्ञानगत वेद्यत्वस्य प्रत्यक्षत्वं तदा अनुव्यवसाय ज्ञानेन व्यवसाय ज्ञानस्य प्रत्यक्षत्वं तेनैव ज्ञानेन अनुव्यवसाय ज्ञानेन एव यदि व्यवसाय ज्ञान वेद्यत्वस्य प्रत्यक्षत्वं स्वीक्रियेत तदा व्यवसाय ज्ञान यद् वेद्यत्वम् अस्ति तद् वेद्यत्वम् अनुव्यवसाय ज्ञान विषयत्व रूपम्। अतः विशेषण कोटौ प्रविष्टम् अनुव्यवसाय ज्ञानमपि स्वयमेव स्वयमेव अनुव्यवसायेनैव विशेषणीभूतम् अनुव्यवसायमपि गृह्यते। ग्रहणे विशेषणतः स्वस्यापि स्वविशेषित वेद्यत्व ग्रहणे विशेषणतया स्वानुव्यवसाय तद विशेषित वेद्यत्वं यदि व्यवसाय गतं गृह्यते तदा विशेषणतया प्रविष्टस्य स्वस्य अनुव्यवसायस्य स्वेनैव वेद्यता। का क्षतिः? स्वस्य स्वेनैव वेद्यता इति स्वीकारे का क्षतिः? स्वस्य स्वेनैव वेद्यता अयमेव स्वप्रकाशवादः सौगत मतानुसार। सौगताः बौद्धाः स्वप्रकाशत्वं स्वस्य स्वेनैव वेद्यत्वं स्वप्रकाशत्वं ते स्वीकुर्वन्ति तेषां नये यो हि स्वस्य स्वयमेव प्रकाशः स्वप्रकाशः कर्तृकर्म भाव विरोधः प्रदत्तः तेषां नये सविरोधः नास्ति। तेषां कर्मत्वं भिन्नं। कर्मत्वस्य व्याख्या तैः प्रदत्ता। तत्र भिन्नाशयत्वेन कर्तृकर्म भावः यो दोषः भिन्नाशयत्वेन प्रदीयते तद उच्यते किम नाम कर्मत्वं। तत्कर्मत्व विषये तत्र मीमांसकानामपि एतदेव मतमस्ति यत् स्वसमवेत क्रियाफलशालित्वमेव कर्मत्वम्। स्व असमवेत क्रियाफलशालित्वं कर्म। यथा देवदत्तः ग्रामं गच्छति तत्र संयोगः फलरूपः संयोगस्तु उभयत्रापि परञ्च कर्मत्वं ग्रामस्यैव भवति। कथमिति? उत्तरदेश संयोग रूपः यो हि व्यापारजन्यः संयोग रूपं यद् फलम् अस्ति तत्र उभयत्रापि संयोगस्य उभयत्र संयोगिनी सत्वात्। परञ्च देवदत्तस्य कर्मतः कथं न संभवति। एतस्य कर्मत्वस्य व्याख्या कर्मत्वलक्षणं तैः क्रियते स्व असमवेत क्रिया फलशालित्वम्। देवदत्ते क्रिया फलशालित्वम् अस्ति परंतु स्व असमवेत क्रिया फलशालित्वं नास्ति। यस्याः क्रिया फलशाली देवदत्तः सा क्रिया
गमन क्रिया सा क्रिया गमन क्रिया देवदत्ते समवेता एव अस्ति समवाय संबंधेन वर्तते अतः स्वसंवेत क्रिया फलशालित्वं तत्र कर्मत्वं नास्ति। एवमेव ग्रामे च ग्रामेऽपि संयोग रूपं फलं वर्तते परंच तत्र क्रिया संवेता नास्ति अतः स्वसंवेत क्रिया फलशालित्वं कर्मत्वम् एतद् कर्म कर्म कर्तृः भेदं प्रतिपाद्य तैः निराशा क्रियते अतः स्वस्य स्वेनैव वेद्यता अयमेव स्वप्रकाशता तादृश स्वप्रकाशता अनुव्यवसाये गृहीतुं शक्येत। वेदत्वा सौगत मतानुप्रसंगः न च वेद्यत्वापादक वस्तुत्वादि अनुमान विरोधः पूर्वं तो प्रत्यक्ष विरोधः प्रदत्तः एतस्य बाधः न केवल प्रत्यक्षेण अनुमानेन यदि साध्याभावः गृहीतः स्यात् तदापि बाधः संभवति यदि च शब्द प्रमाणेन तत्र साध्याभावः गृहीतः स्यात् तदापि बाधः संभवति अत्र अनुमानेन साध्याभावः गृहीतुं शक्यते। अनुभूतिः वेद्या स्वयं स्वप्रकाशा भाववती वस्तुत्वात् इति अनुमानेन एतस्य प्रतिवादी अनुमानं साध्याभाव साधनेन तत्र साध्याभाव साधनेन सत्प्रतिपक्षतया अनुमतेः बाधकम् एवंच साध्याभाव निश्चयत्वेन तत्र बाध साध्याभाव साधनेन अनुमतेः बाधकं भवति अतः स एव बाधः अनुभूतिः वेद्या वस्तुत्वात् इति अनुमान विरोधः सत्र प्रतिपक्षता तो निराकरिष्यते अग्रे अनुमान विरोधः अर्थात अनुमानेन यो हि साध्याभावः अनुभूतौ निश्चितः तेन निश्चितेन साध्याभाव रूपेण बाधेन अनुभूतिः स्वयं स्वप्रकाशा इति स्वप्रकाशवती अनुभूति इति अनुमितेः बाधा संभवति तदुच्यते न च एतदपि वदितुं न शक्यते वेद्यत्वापादक अनुभातं विरोधः इति न च कथम् अत्र आशंकते अनुभूतिः वेद्यानुभूतित्वात् इत्यत्र व्याप्ति ग्रहण असिद्धेः व्याप्ते एव ग्रहो न भविष्यति व्याप्ति ज्ञानमेव न भविष्यति कथं भो व्याप्ति ज्ञानं न कथं न भविष्यति सामान्यतया व्याप्ति भवद्भिः न प्रतिपाद्यते अपितु यद यद वस्तु तत्तत् वेद्यम् इति व्याप्ति भवद्भिः स्वीक्रियते वेद्यत्वं नाम ज्ञान विषयत्वम् वे ज्ञान विषयत्वम्
व्यापकम वस्तुत्व व्याप्यम इति व्याप्ति तस्य ग्रह कथं न संभवति भो अत्र उच्यते वस्तुत्वात् वेद्यत्वं साधयता वस्तुत्व हेतुना सर्वत्र वेद्यत्वं साधयता भवतां व्याप्ति कीदृशी यद यद वस्तु तत्तद वेद्यम इति व्याप्तिर अभ्युपेय बोधि सच व्याप्ति कथं न संभवति न संभवति तथा सति अस्याः व्याप्तेः इयं व्याप्ति यद वेद्यम यद वस्तु तद वेद्यम इयं व्याप्ति अस्य व्याप्तेः ग्रहः कथं भवति भविष्यति ज्ञानेन भवतु नाम एन ज्ञानेन अस्याः यद वस्तु तद वेद्यम इति व्याप्तेः ग्रहः ग्राहिका व्याप्तिरस्ति अस्य व्याप्तेः ग्राहकं यदि ज्ञानमस्ति तद ज्ञानं व्याप्तिग्रह समये प्रकाशते न वा यदि ज्ञानमेव न प्रकाशितं तदा व्याप्तेः प्रकाशः कथं भवेत् ज्ञान व्याप्ति ज्ञानमेव साधनं भवति न तु व्याप्ति मात्रम् अतः व्याप्तेः यद वस्तु तद वेद्यमिति व्याप्तेः यद ज्ञानं तद ज्ञानं व्याप्ति ग्रहे प्रकाशितं न वा यदि तद समये न स्फुरति यतस्य भवतां मते स्वतः स्फुरणं नास्ति यदा व्याप्ति ज्ञान विषयक अनुव्यवसायः जायेत तदैव व्याप्ति ज्ञानस्य स्फुरणं भविष्यति व्याप्ति ज्ञानवान् अहमस्मि इति अनुव्यवसायेन व्याप्ति ज्ञानस्य स्फुरणं भवति व्याप्ति ग्रह समये न स्फुरणं भविष्यति पक्षद्वयम् यदि व्याप्ति ग्रहण समय स्फुरते एकः पक्षः न स्फुरति द्वितीयः पक्षः आद्य यदि स्फुरति व्याप्ति ज्ञानं व्याप्ति ज्ञान कालेव व्याप्ति ग्रह कालेव अस्फुरति यदि अयं पक्षः स्वीक्रियते तदा तस्य स्वेनैव स्फुरणं यदि तस्य व्याप्ति ज्ञानस्य व्याप्ति ग्रह काले अस्फुरणं स्वीक्रियते तदा स्वेनैव स्फुरणं स्वीक्रियते यदि तदा सौगत मत बौद्ध मत प्रवेशः बौद्ध मतेन स्वेन स्वेन स्फुरणे सौगत मतानुमत स्वप्रकाशत्वा स्वप्रकाशता स्वीकर्तव्य एवंच तदस्फुरणस्य स्वहेतुतायाः अपि अनंगीकारे यदि च स्वीक्रियते तदस्फुरणस्य माने व्याप्तेः ज्ञानस्फुरणस्य स्वहेतुतायाः स्वहेतुतापि नास्ति भिन्न भिन्न इयं रीते सौगतैः स्वस्य स्फुरणे प्रकाशे स्वस्य हेतुता स्वीक्रियते ज्ञानस्य प्रकाशे
ज्ञानस्य हेतुता अस्ति, अन्यस्य ज्ञानातिरिक्तस्य हेतुता नास्ति, तैः स्वीक्रियते स्वेनैव स्फुरणम्। वेदान्तिभिः ज्ञानस्फुरणे ज्ञानस्यापि हेतुता नास्ति। अतः तद्वदेव उभय पक्षस्य प्रथम पक्षे यदि व्याप्ति ज्ञानस्य स्वेनैव स्फुरणं तदा सौगत मत अभिमत स्वप्रकाशतापत्ति है। यदि व्याप्ति ज्ञान से व्याप्ति ग्रह समय स्फुरं तो भवति, परंतु व्याप्ति ज्ञानस्यापि व्याप्ति ज्ञान स्फुरणे हेतुता नास्ति। अनंगीकारे वेदांत सिद्धांताभिमतं स्वप्रकाशत्वं त्वया अभिविगतम्। एतदेव अस्माकमपि वेदान्तीनां स्वप्रकाशत्वम्। यत्र ज्ञानस्य स्फुरणे ज्ञानस्यापि हेतुता नास्ति, अतः निर्हेतुकं प्रकाशत्वम्। निर्हेतुक प्रकाशः एव स्वयं स्वप्रकाशकः, स्वयं स्वप्रकाशः इति वेदान्तीनां मतम्। अतः व्याप्ति तदेव यद वेद्यम तद यद वस्तु तद वेद्यम इति व्याप्ति तस्य व्याप्तेः यद ज्ञानम तद ज्ञानम व्याप्ति ग्रह काले प्रकाशते नावा यदि प्रकाशते तदा स्वेनैव प्रकाशते तदा स्वेनैव प्रकाशते इति पक्षद्वयम्। स्वेनैव प्रकाशते यदि स्वीक्रियते तदा स्वेनैव प्रकाशः सौगतमत प्रवेशः। यदि च व्याप्ति ग्रह समये व्याप्ति ज्ञानस्य प्रकाशस्तु भवति, परंतु तत्र व्याप्ति ज्ञानस्यापि हेतुता नास्ति। यदि इयं मतिः भवतां तदा अस्माकं स्वप्रकाशत्वं भवद्भिः अभिमतम्। द्वितीय यदि च व्याप्ति ज्ञानम व्याप्ति यद वस्तु तद वेद्यम यदि व्याप्ति एतद विषयकम एतद व्याप्ति विषयकम यत् ज्ञानम व्याप्ति ग्रह समये न प्रकाशते इति मतिः। द्वितीय संवित लक्षण वस्तु विशेषस्य। अतः व्याप्ति ग्रह काले व्याप्ति ज्ञानस्य स्फुरणं नास्ति। संवित लक्षण वस्तु विशेषस्य संवित लक्षण वस्तु विशेषस्य अस्फुरणात्। संविद लक्षणं यस्य वस्तुनः तस्य सर्वमपि वस्तु संविदपि वस्तु तच्च संविद व्याप्ति संविद तच्च व्याप्ति संविद व्याप्ति ग्रहेण न प्रकाशते। यद वस्तु तद वेद्यम इयं व्याप्ति वस्तु च संविद वस्तु संविद लक्षण वस्तु विशेष अस्फुरणात् न प्रकाशः अर्थात वेद्यत्वं न संजातम्। अतः तस्मिन्नेव व्यभिचारः। संवित लक्षण वस्तु संविदेव स्वरूपम यस्य वस्तुना तद स्वरूप लक्षण से विशेषस्य किम व्याप्ति ज्ञानस्य। यदि व्याप्ति ग्रह काले प्रकाशः नास्ति वेद्यत्वं नास्ति तदा वस्तुत्वं तु तत्र अस्ति वेद्यत्वं नास्ति। अतः व्यभिचारः अस्फुरणात् सर्वोपसंहारवती यया व्याप्त्या सर्वेषाम् उपसंहारः सा व्याप्तिरेव अस्तमियात्। व्याप्ति यद वस्तु
तद वेद्यम वस्तुश्च व्याप्ति विषयकम ज्ञानम तत्र वेद्यत्वम न सिद्धम यतस्य स्फुरण काले व्याप्ति ग्रह काले तस्य वेद्यत्वम न गृहीतम अतः येन सर्वः उपसंहारः सा व्याप्ति सर्वस्यापि उपसंहारः व्याप्तिरेव पक्षता ज्ञानस्य हेतु ज्ञानस्य अथ च यो हि परामर्शः सच व्याप्तिधीनः एव तो व्याप्त्या एव उपसंहारः समेषाम् अनुमिति कारणभूतानां कारणानां भवति यानि अनुभूतौ अनुमितौ कारणानि पक्षज्ञानं हेतुज्ञानं परामर्शः सर्वत्रापि हेतुत्वेन व्याप्ति गृह्यते अतः यदि सा व्याप्तिरेव अस्तंगता तदा का कथा अन्येषां कारणानाम् इति कुतो अनुमान प्रसरः कुतस्तरां च प्रगतस्य हेतु सप्रति साधनता येन प्रतिसाधनेन साध्याभावः साध्यते तच साध्याभावः सिद्धा सन्बाध बाधतामेति स कुतः संभवति अपरस्य दोषः दीयते अपरः दोषः कः तत्र उच्यते यद वेद्यं यद वस्तु तद वेद्यम् इति वस्तुत्व हेतुना यद वेद्यत्वं प्रतिपाद्यते भाट्टानान्वये ज्ञाततायां व्यभिचारः भाट्टैः ज्ञानेन विषये ज्ञानेन विषये ज्ञातिता समुदेति अतः ज्ञान विषयता रूपा कश्चित् धर्म विशेषः ज्ञातता तस्याः ज्ञाततायाः प्रत्यक्षत्वं ज्ञान विषयत्वं तैः न स्वीक्रियते अतः ज्ञातता ज्ञानेन विषये ज्ञातता जन्यते सा च ज्ञातता तद ज्ञान विषयः नास्ति तदुत्तरं च ज्ञातता लक्षण ज्ञातता हेतुक अनुमानेन ज्ञानस्य प्रमाणस्य प्रमाणानां प्रामाण्यं तैः स्वीक्रियते तत्र ज्ञाततायां वेद्यत्वं नास्ति वस्तुत्वमस्ति अथ च नैयायिकादेरपि वस्तुत्व हेतु व्यभिचारग्रस्तः कथम वेद्यत्वस्य धर्मतया वेद्यत्वं धर्मः अतः यो धर्मः सच धर्मः क्वचित् निष्ठत्यन्ता भाव प्रतियोगी यो हि धर्मः पृथिव्याः यो धर्मः गन्धः सा क्वचित् निष्ठत्यन्ता भाव प्रतियोगी एवमेव यस्य कस्यापि यो हि धर्मः भवति शुक्लस्य शुक्लत्वं धर्मः सोऽपि यत्र क्वचित् निष्ठत्यन्ता भाव प्रतियोगी तद्वदे वेद्यत्वं धर्मः सापि क्वचित् निष्ठत्यन्ता भाव प्रतियोगी रो भविष्यति यन्निष्ठत्यन्ता भाव प्रतियोगी भविष्यति वेद्यत्वं धर्मः स वेद्यो न भविष्यति तत्र वेद्यत्वाभावः भविष्यति अवस्तुत्वं तत्र स्यात्
वेद्यत्व वेदताया धर्मतया अत्यंता भाव प्रतियोगित्वात् अवेद्यत्व से कस्यचित् संभवेन। यदि कश्चित् वेद्यः स्यात् तत्रैव वेद्यत्वाभावः स्यात्। अतः वेद्यत्वाभावः अवश्यमेव अभ्युपेयः। एतस्य वेद्यत्वं धर्मः यत्र कुचित् निष्पन्नता भाव प्रतियोगिर्भवति। अतः वेद्यत्वस्यापि यदि किंचित् स्वतन्त्रता भाव प्रतियोगित्वं नैयायिकैः स्वीक्रियते अयत्र च वेद्यत्वाभावः स अवेद्यः तत्र वस्तुत्वं संभवति। अतः वस्तुत्वं वेद्यत्वाभाववृत्तिः इति। केवलान्वयत्वेन अभिमतस्य हेतोः यद् वस्तुः तद् वेद्यम् इति। केवलान्वयत्वेन अभिमत हेतोः वस्तुत्वस्य संभावित विपक्षतया विपक्षः संभाविताः। यतस्य नैयायिक मीमांसकानां मते विपक्षः ज्ञातता तत्र वेद्यत्वं तैः न स्वीक्रियते। एवञ्च वेद्यत्वस्य धर्मत्वात् तद् वेद्यत्वात्यन्ताभावः यत्र कुत्रचित् अस्ति तत्रापि वेद्यत्वं नास्ति वस्तुत्वम् अस्ति। अतः यदि संभावित विपक्षाः यदि संभाविताः सन्ति तदा यद वस्तु तद वेद्यमिति केवलान्वयी धर्मत्वेन प्रयोजकम् इदम् अनुमानं न भवति। संभावित विपक्षतया विपक्षबाधक तर्कमन्तरेण यदि संभाविताः विपक्षाः सन्ति अतः संभावित विपक्षेषु विपक्षबाधक तर्कं विना प्रयोजकं न भवति। तत् तर्कः उन्नेयः यथा अस्माभिः अनुभूतेः अननुभाव्यत्वे प्रकाशत्वाभावे ये तर्काः ये दोषाः ते तर्केण निरस्ता न हि अनुभूति वेदत्वे वस्तुत्वानुपत्तिः। अयमेव तर्कः। यदि अनुभूतिः अवेद्या स्यात् तदा वस्तुत्वानुपत्तिः। अयं तर्कः दातुं न शक्यते। अनुभूति अवेद्यत्वे यदि वस्तुत्व अनुपत्ति है वो अनुभूति यदि अवेद्या स्यात् तदा अनुभूते वस्तुत्वमेव न स्यात्। अयं तर्कः बहुधा प्रतिपाद्यते। अतः अनुभूति वेद्या अनुभूति यदि वेद्या न स्यात् तदा अनुभूते वस्तुत्वमेव न स्यात्। अयं तर्कः न दातुं शक्यते। कथं? स्वतः सिद्धतायामपि तदुत्पत्तेः अनुभूतिः वेद्या न भवतु परन्तु तस्याः वस्तुत्वं स्वतः सिद्धतायामपि उत्पद्यते। अनुभूति स्वतः सिद्धः अतएव तत्र वेद्यताभावेपि वस्तुत्वं संगच्छते। एवञ्च लक्ष्यत्वं न्याय विषयत हेतुरपि यथोक्तम् ऊहिनीयम्। लक्ष्यत्व न्याय लक्षक अनुभूति पदम स्वाजन्य अनुभूति लक्षक अनुभूति पदम स्वलक्ष्य गोचर ज्ञान विषयत्वं लक्षक पदत्वात् इति इत्यत्रापि
लक्ष्यत्व न्याय विषयत्व हेतु हो अपि यथोक्तम ऊहनीयम तदेव अग्रे कल्पयते। मन्ने पंचवादनम संजातम अस्य ग्रंथस्य अयमंशः सुप्रकाशत्व अनुमानांशः सर्वोपि समाप्तिमपि न इष्यति। एवंच अत्र समाप्ति दिवसे अस्माकं कुलपति महाशयाः समुपस्थिताः भविष्यन्ति। तेषां कृते अयमेव समयः प्रदत्तः, अतः ते अत्र समागत्य संबोधयिष्यन्ति। सर्वे प्रतिपागिनः अथ च अग्रे ज्ञानधारायाः या व्यवस्था कथम इयं ज्ञानधारा अग्रे प्रचलिष्यते, कस्य ग्रन्थः अग्रे पाठयिष्यते, तत् सर्वम् उद्घोषयिष्यन्ते कुलपतिभिः। अतः राजेश्वर ओ राजेश्वर, जी हेलो। हाँ गुरु जी। कुलपति जी आ गए? कुलपति जी आ गए? नहीं, बस आ रहे हैं, हम अभी फोन करते हैं उनको। अतः लक्ष्यत्व न्याय विषयत्व हेतुरपि यथोक्तम ऊहनीय। लक्ष्यत्व न्याय विषय हेतु अनुभूति में ये इस प्रकार वेद्यत्व साधक लक्ष्यत्व न्याय विषयत्व हेतु में भी वेद्यत्व साधक लक्ष्यत्व न्याय विषय हेतु आते न च लक्षक पदत्वेन लक्ष्य विषयक ज्ञान जन्यत्वम अनुमेयम हेतु असिद्धत्वात् तदेव उच्यते। कथम ऊहनम करणीयम लक्षक पदयनुभूति पदम लक्षक अनुभूति पदम स्वलक्ष्य ज्ञान स्वलक्ष्य गोचर ज्ञान जन्यम लक्ष्य पदत्वात् अत्र लक्ष्य विषयक ज्ञान जन्यत्वम हेतु असिद्धे है। हेतु असिद्धि कहा सिद्धि तदुच्यते। न हि अनुभूति पदम अनुभूतिम लक्ष्यति तवाधिमतम। लक्षक अनुभूति पदमेव पक्षत्वेन भवद्भिः गृहीतं न। यदि भवतां मते अनुभूति पदम लक्षकम स्यात्, लक्ष्य अनुभूति लक्षक अनुभूति पदम लक्षकम स्यात् लक्षणया वृत्त्या विषय बोधकम स्यात् तदैव भवतां मते लक्षक पदम इति आशयत्वेन लक्षक अनुभूति पदम आशयत्वेन गृहीतुं शक्यते। भवतां नयेतु अनुभूति पदम लक्षक पदम नास्ति अपितु सक्तम पदम न तो लक्षक पदम। लक्षणावृत्त्या न बोध्यते स्वविषयमपि शक्त्या बोध्यते। लक्षक पदमेव न हि अनुभूति पदम अनुभूतिं लक्ष्यते। अनुभूतिमिति लक्षयेत अनुभूति पदम तदेव लक्षक पदम स्यात् न तो तद्वाचकत्वेन स्वीकारात्। अतः वाचकम अनुभूति पदमेव भवतां मते पक्षत्वेन गृहीतुं शक्यते न तो लक्षक अनुभूति पदत्वेन। एवंच किंच लक्ष्य ज्ञान शब्देन
लक्ष्य कर्मकम स्फुरणम किं वा तद विषयम स्वलक्ष्य गोचर ज्ञान विषयत्वं साध्य तदा उच्यते स्वलक्ष्य गोचर विषयम। लक्ष्य है वो गोचर माने लक्ष्य ज्ञानम अनुभूति लक्ष्य ज्ञान जन्यत्वं स्वीक्रियते तदुच्यते लक्ष्य ज्ञान शब्देन। लक्ष्य कर्मकम स्फुरणम यदवा लक्ष्य विषयकम स्फुरणम उत अस्फुरण मात्रम ज्ञानम स्फुरणम। यदि लक्ष्य ज्ञान पदेन लक्ष्य कर्मकम स्फुरणम स्वीक्रियते यद्वा लक्ष्य स्फुरण यद लक्ष्य विषयकम स्फुरणम स्वीक्रियते यद्वा अस्फुरण मात्रम किं वा तद विषयन्तःकरण वृत्ति विलक्ष्यते। लक्ष्य विषयक अंतःकरण वृत्ति इति चत्वारः पक्षाः उद्भाव्यन्ते। लक्ष्य ज्ञान गृहीतम् ज्ञानम स्फुरणम लक्ष्य विषयः अतः लक्ष्य कर्मकम स्फुरणम यद्वा लक्ष्य विषयकम स्फुरणम यद्वा लक्ष्य स्फुरणम यद्वा स्फुरण मात्र तद विषय को तो लक्ष्यम नास्ति। यद्वा नहीं आएगा जी आ गए हैं सब दोनों लोग आ गए हैं। कुलपति जी भी आ गए हैं और प्राचार्य जी। हाँ अत्र समापयामि। अतः इति चतुर्विधाः पक्षाः उद्भाविताः लक्ष्य ज्ञान पदेन किं गृह्यते तत्र चतुर्विधेषु अपि पक्षेषु द्विषः तत्र आद्यः न स्वीकर्तुं शक्यते। लक्ष्य कर्मकम स्फुरणम लक्ष्य ज्ञानेन स्वीकर्तुं न शक्यते यतस्य अतीत वेद्य लक्षक पदेषु व्यभिचारः। अतीत अतीतो घटः अतः घट इति पदम अतीतम घटार्थम यदा बोधयति यद्वा अतीतम अतीतः यः कश्चित् पदार्थः अतीतः यः यो शब्दः अतीतो यो शब्दः स अतीतेन शब्देन यत् अर्थलक्षकत्वम् अस्ति अतीतादि अर्थलक्षकत्वम् अस्ति येन केनापि शब्देन यो लक्ष्यः स अतीतः अतीतादित लक्षक पदेषु व्यभिचारः संभवति। कथं तत् लक्षक कर्मक स्फुरणं नास्ति तस्य ज्ञानस्य। यतः कर्मता तस्य विषयस्य भवति यो विषयः समुपस्थितो भवति। यद लक्षक पदम अतीतस्य लक्ष्यस्य बोधकं तत्र अतीतर्थस्य अस्फुरणं प्रकाशः न संभवति अतत्र लक्षक पदत्वम् अस्ति अतः व्यभिचारः नेतरे सिद्ध साधनत्वादिति दोषाः अत्र संभविष्यन्ति। अयमपि पक्षः दीर्घेन कालेन तत्र प्रतिपादयितुं शक्यते। अतः अत्रैव पाठस्य परिसमाप्तिः क्रियते। अथान्तरम् अस्माकं परमान्याः पूज्याः कुलपतयः
समागताः येषां निर्देशनेन इयं ज्ञान चर्चा प्रचाल्यमाना अस्ति, अतः तेषां निर्देशानुसारमेव अग्रे कः ग्रन्थः पाठयिष्यते इति तेषां निर्देशानुसारमेव अग्रे इयं ज्ञान चर्चा प्रचलिष्यति। अतः तान् पूज्यान् सर्वशास्त्र निष्णातान् कुलपतिवर्यान् प्रार्थये यत् स्व उद्बोधनेन अस्मान् अनुगृह्णन्तु सनाथयन्तु इति पूज्याः मान्याः कुलपतयः। नमस्काराः। मम शब्दः श्रूयते? आम् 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 श्रूयते श्रूयते। आम् श्रूयते। सदाशिवसमारम्भां शङ्कराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरुपरम्परां। सर्वादौ सर्वविद्याधिष्ठात्रीं भगवतीं शारदाम्बां प्रणमामि। अहम् अमन्दमानन्दम् अनुभवामि यत् सप्तदिवसीया इयं चित्सुखावह कार्यशाला चित्सुखी ग्रंथम आश्रित्य संपादिता। तत्र महाविद्यालय परिवारः कलिकातास्थः अभिनन्दनीयः यदनेन महाविद्यालयेन एतादृशः उद्ग्रन्थः अत्यन्तं भारतीय दर्शने यस्य ग्रन्थस्य अत्यन्तं महत्वपूर्णं स्थानमस्ति तादृशः ग्रन्थः अध्ययनाध्यापन क्रमे चितः तदाश्रित्य तं ग्रन्थम् आश्रित्य एषा कार्यशाला अध्ययनशाला प्रचलिता इति महाविद्यालय परिवारं सप्राचार्यं ते महाविद्यालयस्य समग्रमपि परिवारम् अभिनन्दामि। अस्यां कार्यशालायाम् अध्यापकरूपेण प्रथमदिनादारभ्य अन्तिमदिनपर्यन्तं विद्यमानाः अस्माकं विश्वविद्यालयस्य वरिष्ठाः आचार्याः सम्मान्याः आचार्य रामकिशोर त्रिपाठी महोदयाः अध्ययनाध्यापने एव तपः मन्वानाः प्रातरारभ्य शयनपर्यन्तं केवलं तेषां समयः अध्ययन अध्यापन लेखन शास्त्रचिन्तनादावेव गच्छति तादृशाः आचार्याः अस्य ग्रन्थविशेषस्य अध्यापनेन परश्शतान् छात्रान् अनुगृहीतवन्तः इति तान् अपि अहं सादरम् अभिनन्दामि। अहं सूचितः यदस्यां कार्यशालायां देशस्य विदेशस्य च प्रायः 500 छात्राः संलग्नाः आसन्। सर्वेषां मार्गदर्शनं जातम्। एतादृशस्य ग्रन्थरत्नस्य चर्चा अवगमश्च सुलभः नास्ति, परन्तु आचार्याणाम् अत्यन्त सरलया शैल्या एवं दुरवबोधः अपि ग्रन्थः सुबोधः जातः इति सर्वे अनुभवन्ति। तेषाम् एषा शैली सरलरीत्या उद्ग्रन्थान् अपि कठिनग्रन्थान् अपि पाठयन्ति। एषा परम्परा अग्रेपि प्रचलिता भविष्यति। चित्सुखी ग्रन्थः अद्वैत सिद्धान्तस्य मूलभूतः ग्रन्थः। यत्र तादृशाः बहवः सिद्धान्ताः अद्वैत सिद्धि संपादनार्थं प्रस्थापिताः सन्ति, यान् सिद्धान्तान् आश्रित्य अग्रेतनाः ग्रन्थाः बहवः बहुसंख्यायां ग्रन्थाः आचार्यैः निर्मिताः सन्ति। चित्सुखी ग्रन्थस्थान् प्रायः बहून् विषयान् आश्रित्य द्वैताचार्याः बहून् बह्वीः शङ्काः उपस्थापयन्ति। तत् खण्डन विषयेण च अद्वैत सिद्धान्तानां खण्डनाय प्रयासं कुर्वन्ति इति बहुषु द्वैत ग्रन्थेषु
बहुषु द्वैतग्रन्थेषु अस्य ग्रन्थस्य उद्धरणं दृश्यते, अस्य एतद् ग्रन्थविषयिणी चर्चा दृश्यते। अतः अपि अयं ग्रन्थः विशिष्टं स्थानम् आवहति भारतीयदर्शनवाङ्मये। अनुसन्धानदृष्ट्यापि शोधदृष्ट्यापि अस्य ग्रन्थस्य वैशिष्ट्यमस्ति। कुत्र कुत्र एतस्य ग्रन्थस्य चर्चा अस्ति, केषाञ्च ग्रन्थानाम् अत्र चर्चा अस्ति इति बहवः विषयाः अस्माभिः शोधदृष्ट्या अपि निर्णेतुं शक्यन्ते इति शोधदृष्ट्या अपि अनुसन्धानदृष्ट्या अपि अयं ग्रन्थः उत्तमोत्तमः इति अहं भावयामि। अस्य ग्रन्थस्य स्वप्रकाशत्व विचारः मन्ये स्वप्रकाशत्व विचारम् आश्रित्य इयं कार्यशाला संपादिता। स्वप्रकाशत्व विचारः अद्वैत सिद्धान्तस्य मूलभूत सिद्धान्तः। तं सिद्धान्तं भवन्तः सर्वेपि अनेन ग्रन्थमाध्यमेन एतद् ग्रन्थमाध्यमेन ज्ञातवन्तः। वस्तुतः अस्माकम् इयं भारतीया परंपरा ग्रन्थानाम् अक्षरशः अध्ययनं करणीयम्। एतदेव पंक्तिपाण्डित्यम् इत्युच्यते। पंक्त्यर्थः नावबुध्यते चेत्, पदार्थः नावबुध्यते चेत्, वाक्यार्थः नावबुध्यते चेत् ग्रन्थकर्तुः तात्पर्यार्थः अवगन्तुं न शक्यते। पदतात्पर्यं वाक्यतात्पर्यं द्वयमपि अस्माभिः आत्मसात् करणीयम्। तत् तावन्न भवति यावत् पर्यन्तम् अस्माभिः ग्रन्थः पंक्तिशः न अध्याप्यते, न च अधीयते। आधुनिक पद्धतौ ग्रन्थानां सारः कथञ्चित् संगृह्य बोध्यते छात्राणां पुरस्तात्। तच्च पल्लवग्राहि पाण्डित्यम् इति नाम्ना प्रसिद्धमस्ति। तलस्पर्शि पाण्डित्यं तु अस्माकं या परंपरा प्राचीना गुरुशिष्य परंपरा, गुरुकुलेषु प्रचलिता परंपरा सैव परंपरा अस्ति। संपूर्णानंद संस्कृत विश्वविद्यालयः सर्वदा तामेव परंपरां परिपालयन् तिष्ठति। अत्र प्रक्रियासु वयं न ध्यानं दद्मः, वयं क्रियासु ध्यानं दद्मः। क्रिया केवलम् उत्तरम् इति वयं मन्वानाः स्मः। अतः अल्पः अपि ग्रन्थः पठितश्चेत्, ग्रन्थस्य भागमात्रमपि पठितं चेत्, किन्तु अक्षरशः पठितं चेत् तात्पर्यार्थावबोधः सम्यक् सम्भवति। अतः एषु 7 दिवसेषु यत् प्रकरणम् अस्माभिः अनुशीलितं, तत् प्रकरणम् अस्माकं कृते दृढं जातम् इति मन्यते अस्माभिः। भवद्भिः इतः परं तूष्णीं न स्थातव्यम्। यावत् पठितं तावतः भागस्य असकृत् आवर्तिः कर्तव्या। आवृत्ति विषये असकृत् उपदेशः अपि तत्र भगवता सूत्रकारेण कृतः अस्ति। सः अन्यस्मिन् सन्दर्भे अस्ति, परन्तु सः सन्दर्भः अत्रापि आनयितुं शक्यते। भगवता यतः आवृत्तेः असकृत् उपदेशः कृतः अस्ति, तस्मात् अस्माभिरपि आवृत्तिः कर्तव्या। आवृत्त्या संस्कारः दृढो भवति। दृढः संस्कारः यदा भवति तदा तस्य नाशः न भवति। दृढता यदा आगच्छति तदा उद्बोधक समवधानं झटिति भवति। प्रश्नस्य समाधानं त्वरितम् अस्माकं पुरतः आगच्छति इति संस्कारदार्ढ्यस्य अयं महिमा अस्ति। अतः भवद्भिः आवृत्तिः पुनः पुनः अनुशीलनं सर्वदा करणीयम्। आचार्याः सर्वदा सन्नद्धाः सन्ति। भवताम् इतः परमपि भवतां मनसि कापि शङ्का भवति चेत् दूरवाणी माध्यमेन तेषां पुरस्तात् शङ्का उपस्थापनीया। ते समाधाने दत्त श्रद्धाः सन्ति, सर्वदा उपलब्धाः सन्ति। अतः नायं विषयः भवद्भिः त्याज्यः। इतः परम् अन्यान्यपि प्रकरणानि क्रमेण भवतां हिताय, भवतां कल्याणाय उपदिष्टानि भविष्यन्ति इति वयं चिन्तयामः। इतः परं भवद्भिः अद्वैत सिद्धेः पंचमिथ्यात्व निरुक्तिपर्यन्तो भागः
सम्यक् अधिगतः मिथ्यात्व निरूपणपर्यन्तं सम्यक् अधिगतः सः अनुशील्यमानः एव स्यात् भवद्भिः। इतः परं वयं दिनद्वयस्य विरामं स्वीकृत्य पुनः 23 दिनाङ्कात् आरभ्य निरुक्त्यंशं पठिष्यामः। एतावता अस्माभिः साध्यनिरुक्तिः पठिता, साध्यस्वरूपं पठितम्। इदानीं तादृशं मिथ्यात्वरूपं साधयितुं हेतुः कः प्रभवति, कीदृशः हेतुः मिथ्यात्वरूप साध्य साधनाय अलं भवति इति तादृशस्य हेतुसमूहस्य बहवः हेतवः आचार्यैः उपस्थापिताः। दृश्यत्व, जडत्व, परिच्छिन्नत्व, अंशित्वादयः। तेषु च हेतुषु पूर्वपक्षिणा बहवः दोषाः, व्यभिचारादिदोषाः, अनन्तरम् उपाधीनाम् उद्भावनम्। अयं यः संवादः अत्यन्तं रमणीयः अस्ति। भवतां सूचनार्थम् अहं वदामि यत् एतादृशाः संवादाः अन्यत्र कुत्रचित् नोपलभ्यन्ते। द्वैताद्वैत संवादः अत्यन्तं प्रबलः अयं संवादः अस्माकं भारतीयदर्शने उपलब्धः। स च संवादः अस्माभिः अवश्यम् आत्मसात् करणीयः। अतः 23 दिनाङ्कात् आरभ्य हेतुनिरुक्तिं 23 दिनाङ्कः भवतां कृते अनुकूलः त्रिपाठी महोदय? आम् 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 23 दिनाङ्कात् 23 दिनाङ्कात् आरभ्य हेतुनिरुक्तिः नाम उपाधिवादपर्यन्तं भागः अस्माभिः अद्वैतसिद्धेः पठिष्यते। तावता च कालेन मान्य 10 दिवसात्मकः अयं कालः निर्धारितः स्यात् किं तत् चिन्तयन्तु। एतत् उपाधिवादपर्यन्तं भागः कति दिवसेषु पाठयितुं शक्यते? मन्ये 8 दिनानि पर्याप्तानि भवेयुः भवन्तः यथा पाठयन्ति। तर्हि पश्यन्तु, तद्विचारे स्थापयन्तु। परन्तु यथा उपाधिवादपर्यन्तं हेतुनिरुक्ति पूर्तिमेष्यति। यथा बालानां सुखबोधः स्यात् तया रीत्या भवन्तः पाठयन्त्येव। तां रीतिम् अनुसृत्य कति दिनानि भविष्यन्ति भवन्तः विचिन्त्य श्वः अस्य प्रसारणं कुर्वन्तु। 23 श्वः परश्वश्च अनध्ययनम् अस्ति, अतः तेषु दिनेषु पाठः न भविष्यति। तदुत्तरदिनात् आरभ्य सर्वे इमे संलग्नाः भविष्यन्ति। प्राक्तनः ये अस्माकं प्रतिभागिनः अद्वैतसिद्धेः तेपि संलग्नाः भविष्यन्ति। अतः अधिकाधिकजनानां यथा कल्याणं भवेत् तथा भवन्तः चिन्तयन्तु। एवमेव क्रमेण एषा परम्परा। इतः परम् अस्य कार्यक्रमस्य नाम कार्यशाला इति न भविष्यति, स्वाध्यायशाला भविष्यति। तत्र वर्क्शाप् इति आङ्ग्लभाषायाम् अस्ति। तस्य अस्माभिः इदानीम् अनुवादः स्वाध्यायशाला इति क्रियते। अस्माभिः कार्यं न क्रियते, तत्र स्वाध्यायः प्रवचनं च भवति। स्वाध्यायप्रवचनशाला एषा भविष्यति। तदेव तपः वस्तुतः। अस्माकं कार्यशाला तु आधुनिकविद्यानाम् अध्ययने भवति। एषा अध्यात्मविद्या। अध्यात्मविद्यानां तु स्वाध्यायः भवति। स्वाध्यायपर्यन्तम् अध्ययनम् अस्माभिः स्वाध्यायोऽध्येतव्यः इति अस्माकं भगवती श्रुतिरपि वदति। अतः स्वाध्यायशाला एषा इति स्वाध्यायशाला इति नाम्ना इतः परं व्यवहृता भविष्यति। एतत् अस्माकं कृते अत्यन्तं प्रमोदस्य विषयः। यद्यपि भगवता एषा आपत्तिः, एषा आपद् अस्माकं पुरस्तात् समानीता अस्माकमेव दोषवशात्, अस्माकमेव अपराधवशात्, परन्तु तस्याः आपदः अस्माभिः लाभ एव गृह्यते। अवसरत्वेन सा आपत्तिः अस्माभिः प्राप्ता। यदि भवन्तः कक्षायां पाठयिष्यन्ति चेत् 10, 15, 20 वा छात्राः आगच्छेयुः, 50 वा अधिकाधिकम् आगच्छेयुः। अत्र तु शतशः सहस्रशः संख्यायां छात्राः जिज्ञासवः, अनुसन्धातारः उपकृताः भवन्ति इति अयं विशिष्टः कश्चन अवसरः भगवतः दत्तः। अस्य अवसरस्य अधिकाधिकं लाभः अस्माभिः ग्राह्यः। सम्पूर्णानन्द संस्कृत विश्वविद्यालय अत्र अग्रगामी भवति, अग्रेसरः भवति इति वयम् अत्यन्तं प्रसन्नाः स्मः।
भवतां सर्वेषामपि सहकारं सम्प्रार्थ्य पुनः पुनः एतस्याः कार्यशालायाः साफल्याय सर्वानपि साधुवादैः अभिनन्द्य विरमामि। धन्यवादः। हाँ, प्राचार्य जी से बुला दो कुछ, माने धन्यवाद कुलपति जी आए हैं कार्यशाला के विषय, प्राचार्य जी को कह दो। जी, मैं निवेदन करना चाहता हूँ हमारे यशस्वी प्राचार्य जी को कि महाविद्यालय पक्ष से कुछ अपना हम लोगों को दिशा निर्देश दें और धन्यवाद ज्ञापन करें। वो माइक ऑन कर लीजिए सर। वो सामने जो बटन है ना, वो स्क्रीन में वो ऑन है। स्क्रीन पर एक माइक्रो, जी अभी ठीक है? ऑन हो गया जी। परम श्रद्धेय कुलपति जी प्रोफेसर राजाराम शुक्ल जी, परम श्रद्धेय रामकिशोर त्रिपाठी जी, वेबिनार से जुड़े समस्त विद्वान और मित्रों, सर का आदेश हुआ कि मैं कुछ बोलूं। मैं तो लाभ ले रहा था सुनने का, क्योंकि ऐसे कट गए हो। पर आवाज थोड़ा कट कट के आ रही है सर। अच्छा, जी कट गए हैं, म्यूट हो गए। नहीं म्यूट नहीं हुआ, नेटवर्क के कारण। अब देखते हैं, फोन करते हैं। हेलो, हाँ हेलो, आ रहा है जी, वो नेट हाँ, जी आ रही है गया। आवाज। फिर करेगा। हेलो, हाँ। जी आ रहा है आवाज? हाँ, आ रही है, बीच बीच में कट जा रही है। अच्छा। जी जी, तो मैं तो सुनने का लाभ ले रहा था, क्योंकि ऐसे विद्वानों को सुनने का मौका शायद मुझे कभी कभी ही मिला है। और संस्कृत के लिए तो बनारस और संपूर्णानंद ये वैसा ही है जैसे किसी के लिए रोम हो और किसी के लिए मक्का मदीना हो। तो ये बहुत दिन की मेरी अभिलाषा थी कि मैं था कि अगर किसी उपाय से बनारस के आचार्यों को का जो लेक्चर है मैं अपने विद्यार्थियों तक पहुंचा पाऊं, तो ये बड़ा अच्छा रहेगा। क्योंकि देखिए, मैं तो बौद्ध दर्शन बुद्धिज्म का विद्यार्थी रहा हूं। मेरे आचार्य प्रोफेसर महेश तिवारी जी, उन्होंने मुझे यही सिखाया था कि बुद्धिज्म का जो शास्त्र है, इसका बस उद्देश्य है कि दुख को पहचानो और उसका शमन करो। तो दुख और दुख का शमन, यही दो चीजें मेरे दिमाग में घूमती हैं स्वभाव से। शास्त्रों को मैं बराबर देखता रहा हूं कि ये एक चिकित्सा का माध्यम है। जैसे कोई भी आज देखिए, लोग कहते हैं साइकोसोमैटिक बीमारियां इतनी चल रही हैं, कई तरह की बीमारियां चल रही हैं, जो ज्यादातर शायद हमारे गलत जीवन शैली से शुरू हुई, शायद शास्त्रों को नहीं मानने से शुरू हुई। तो मेरे दिमाग में ये बराबर घूमता रहा कि शास्त्र एक बहुत बड़ा तरीका हो सकता है उपचार का। और शास्त्र चिकित्सा, जैसे मैं एक सेमिनार में मैं था, वो विज्ञान का सेमिनार था, और लोगों ने बताया मुझे कि अद्वैत वेदांत ऐसा हर विषय पर बात हो रही थी कि कौन कौन से विषय हमारे कौन कौन से ह्यूमन सिस्टम्स को टच करता है। तो जब अद्वैत वेदांत की बात हुई तो विद्वानों ने कहा कि ये सेंट्रल नर्वस सिस्टम के ऊपरी ट्रैक्ट को ये बहुत प्रभावित करता है। और तब से ये बात मेरे दिमाग में घुस गई कि इसका मतलब ये साइकोसोमैटिक डिजीज जो आज मनोरोग इतना फैला हुआ है,
इसका चिकित्सा कहीं ना कहीं इन्हीं शास्त्रों में है। जो विद्वान इस शास्त्र का मंथन किए हैं, जो इसमें प्रवेश कर पाते हैं, उनके माध्यम से इसे खोजना पड़ेगा। और मैं बराबर एक खोजी की तरह लगा रहा, द्विवेदी जी से भी कहता रहा, जब उनके पिताश्री थे, शरीर में थे, मैं ये बराबर अपनी इच्छा जाहिर करता था कि गुरु जी को अगर लाया जा सके यहाँ पे। तो मैं बहुत आपका धन्यवाद किस शब्दों में दूं सर। आपने 7 दिन समय दिया हमें, और इससे संस्कृत के विद्वान भी बहुत लाभान्वित हुए और हमारी तरह संस्कृत के प्रेमी भी बहुत लाभान्वित हुए। आपका बहुत बहुत धन्यवाद है सर। और कुलपति जी ने भी समय निकाला, अपने व्यस्त समय से इतना समय निकालना आसान नहीं होता है, इसलिए मैं उनका भी बहुत बहुत आभारी हूँ। और इन्हीं शब्दों के साथ मैं वोट ऑफ थैंक्स के लिए द्विवेदी जी को अनुरोध करूंगा कि वो वोट ऑफ थैंक्स दें। जी धन्यवाद सर। अद्य अहम महदानंदम अनुभवामि, जतो हि परमानंदेन निर्विघ्नतया समाप्तिमेति यं सप्तदिवसीय अंतर्राष्ट्रीय कार्यशाला। अत्र सर्वेषां सत्सहयोगेन पूर्णता प्राप्ता। नैकाः दोषाः आसन्, त्रुटयोऽपि अभवन्, तथापि तान् सर्वान् दोषान् अनपेक्ष्य भवन्तः सर्वे सोत्साहेन भागं गृहीतवन्तः अधीतवन्तश्च। अत्र सर्वदा शास्त्ररक्षणे सन्नद्धाः सर्वशास्त्रविशारदाः स्वकीयं व्यस्तताम् अपरिगणय्य समापन सत्रेऽस्मिन् समुपस्थिताः सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य यशस्विनः परम विद्वांसः गुरवः कुलपति महोदयाः स्वकीयवचोभिः अस्मान् मार्गदर्शनं विधाय उपकृतवन्तः। अतः ते गुरवः धन्यवादैः प्रणामाञ्जलिभिश्च विभूष्यन्ते। अत्र समुपस्थिताः सर्वे विद्वांसः प्रतिभागिनः कार्यशालायां काश्याः पाण्डित्य परम्पराम् आश्रित्य पंक्तिशः ग्रन्थाध्ययनेन उपकृताः अभवन् इति मे विश्वासः। जतो हि अस्यां कार्यशालायाम् अस्माकम् आचार्याः परम विद्वांसः प्रोफेसर त्रिपाठी महाभागाः महता परिश्रमेण पंक्तिशः शंका समाधान पूर्वकम् अत्यन्तस्य दुरूहस्य तत्वप्रदीपिका ग्रंथस्य प्रकल्पित स्वप्रकाशत्व इति अंशं पाठितवन्तः उद्बोधितवन्तश्च। अतः तेभ्यः भूयो भूयः आगमनं प्रकटयामि। तेषां चरणकमलयोः प्रणतिपुरःसरं हार्दं कार्तज्ञं समर्पयामि। अत्र संपूर्णानंद संस्कृत विश्वविद्यालयस्य पूर्व कुलपतयः अस्माकं महाविद्यालयस्य सभापतयः विद्वांसः वेदान्तिनः प्रोफेसर अशोक कुमार कालिया महाभागा ये च उद्घाटनावसरे समुपस्थिताः आसन्। तेषां सर्वदा मार्गनिर्देशनम् आशीर्वादं च प्राप्यते। अतः तेभ्यः सश्रद्धया प्रणामाञ्जलिं समर्पयामि। अत्र समुपस्थिताः परम कारुणिकाः परम विद्वांसः अस्माकं महाविद्यालयस्य प्राचार्याः डॉक्टर सोमेश कुमार मिश्र महोदयाः सन्ति। एते महाभागाः सर्वदा संस्कृतस्य शास्त्रस्य च रक्षां कथं भवेत् इति चिन्तयन्ति, कार्याणि च सम्पादयन्ति। एभिः अस्माकं महाविद्यालये प्रायः 12+2012 ईस्वीतः ई-लाइब्रेरी, स्मार्ट क्लास, ऑनलाइन व्याख्यानस्य व्यवस्था परिकल्पिता। तस्मिन्नेव वर्षे विश्व संस्कृत सम्मेलने संयुक्त संयोजकत्वेन कार्यं सम्पादितम्। एकं पूर्व राष्ट्रपति प्रणब मुखर्जी महोदय राष्ट्रपति भवने आयोजिते वर्ल्ड इंडोलॉजी संगोष्ठ्यां भारत सर्वकार पक्षतः भागं गृहीतं। तत्रापि समापन सत्रं सफलतया सञ्चालितम्। एतेषाम् आश्रये वयं सर्वे अध्यापकाः निर्भयेन कार्याणि सम्पादयन्ति। अतः एतेषां
चरणकमलयोः प्रणामाञ्जलिं समर्पयामि। अत्र परम विद्वांसः सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य दर्शन संकाये अध्यक्ष पदमलङ्कुर्वाणः प्रोफेसर सुधाकर मिश्र महाभागाः उपस्थिताः सन्ति, ये च प्रतिदिनम् आदितः अन्तपर्यन्तम् उपस्थित्य अस्मान् उत्साहितवन्तः, अतः तेभ्यः भूयो भूयः प्रणतिपुरःसरं धन्यवादान् समर्पयामि। प्रतिभागिनः बिना कार्यशाला सफला न संभवति, अतः सर्वेषां विदुषां प्रतिभागिनां कृते प्रणतिपुरःसरं धन्यवादान् वितरामि। अस्यां कार्यशालायां मम मित्रवर्याणां विशेषसहयोगं प्राप्तवान् अहं, येषां श्रीरङ्गलक्ष्मी आदर्श संस्कृत महाविद्यालयस्य अद्वैत वेदान्तस्य श्री अनिलानंद महाभागाः सन्ति, श्री गोरक्षनाथ संस्कृत पीठाधीश महाविद्यालयस्य प्रांगेश कुमार मिश्र महाभागाः, मुंबा देवी आदर्श संस्कृत महाविद्यालयस्य डॉक्टर गणपति वी हेगड़े महाभागाः, केंद्रीय संस्कृत विश्वविद्यालयस्य अगरतला परिसरस्य विद्वांसः डॉक्टर अजय कुमार गंधा महाभागाः, डॉक्टर नरसिंहलू महाभागाः, डॉक्टर संबित महापात्र महाभागाः, कालियाचक विक्रम किशोर आदर्श संस्कृत महाविद्यालयस्य दयानंद पाणी ग्रही महाभागाः, श्री माता वैष्णो देवी गुरुकुलस्य डॉक्टर चंदन कुमार मिश्र महाभागाश्च सन्ति। एते सर्वे वेदान्तिनः मित्राणि प्रतिदिनम् एकैकशः संचालनादि कार्याणि सम्पाद्य अस्मान् अनुगृहीतवन्तः उपकृतवन्तश्च, अतः एतेभ्यः मित्रवर्येभ्यः भूयो भूयः धन्यवादान् प्रकटयामि। अन्ये च विद्वांसः मित्राणि सन्ति, येषां सर्वदा सहयोग परोक्षापरोक्ष रूपेण प्राप्यते, अतः सर्वेभ्यः अशेष धन्यवादान् प्रकटयामि। अस्माकं महाविद्यालयस्य अध्यापकाः अध्यापिकाश्च सन्ति, तेषां कृते धन्यवादान् प्रकटयामि। केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतयः कुलसचिवाः धन्यवादार्हाः सन्ति, यतोहि तेषां संरक्षकत्वेन अयं महाविद्यालयः सम्यक्तया प्रचलति। एवं अन्ते च मुख्यातिथि महाभागानां प्राचार्य महाभागानां च आज्ञया शान्ति मंत्रेण कार्यशालायां समाप्यते। अत्र सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। जी बहुत बधाई राजेश्वर, बहुत अच्छा कार्यक्रम हुआ। ऐसे ही करते रहो, काशी का नाम बढ़ाते रहो और अपने गुरु जी की तपस्या को आगे बढ़ाओ, पिताजी की तपस्या को। जी गुरु जी, ये सबके आशीर्वाद से ही संभव है, और आशीर्वाद ही मेरे लिए सबसे बड़ा बल है। योजकस् तत्त दुर्लभः योजकत्वेन भवन्तः यदि सन्ति तदा सर्वा अपि योजनाः सफलतां गमिष्यन्ति। जी प्रतिभागिनां कुलपतयः यदि सन्ति, अतः एतादृशाः या योजनाः ज्ञान चर्चा योजनाः ताः योजनाः सफलतां यतस्य सफलकामाः अस्माकं कुलपतयः, अतः तेषां कामनारूपत्वेन इयं ज्ञान चर्चा प्रचलति, अतः ज्ञान चर्चा सर्वदा सफला भविष्यति मे मतिः। धन्यवाद धन्यवाद। जी अन्ते प्रतिभागिनः सूच्यन्ते यत् उपस्थितानां प्रतिभागिनां कृते प्रमाणपत्रम् अवश्यं प्रदास्यते, किन्तु किञ्चित् समयम् अपेक्षते। 10 दिनाभ्यन्तरे प्रायः अहं प्रेषयिष्यामि। शनैः सर्वेषाम् उपस्थितानां प्रतिभागिनां प्रमाणपत्रं तेषां ईमेल इति स्थानके प्रेषयिष्यामः। यदि काचित् समस्या भवेत् तदा ईमेल माध्यमेन सूचयन्तु, वयं निराकरिष्यामः। धन्यवादः। धन्यवाद सर।
जी जी सर। धन्यवाद। धन्यवादः सर। सर्वेभ्यो नमः। तो बहुत बहुत धन्यवाद। ओह।